जिज्ञासवः कियन्तः सन्ति, कियन्तः पिपुच्छवः सन्ति, कियन्तः पिपठिषवः सन्ति, कियन्तः चिकीर्षवः सन्ति इति वयं ज्ञातवन्तः। एतस्याः विद्याशाखायाः संपूर्ण केंद्रीय संस्कृत विश्वविद्यालये जयपुर परिसरस्याः अस्याः शाखायाः महती प्रतिष्ठा अस्ति। यतः यदारभ्य शलाका परीक्षाः समारब्धाः तासु सर्वास्वपि शलाका परीक्षासु अस्याः शाखायाः ये प्रतिभावन्तः छात्राः पदकं लब्ध्वा अत्र आगच्छन्ति स्म। पदकं लब्ध्वा सर्वमपि विश्वं जगत् संस्कृत जगत् सूचयन्ति स्म। संस्कृतस्य केंद्रीय संस्कृत विश्वविद्यालयस्य इयं शाखा अस्ति। तत्र रामकुमार शर्माणः सन्ति। ततः पूर्वमपि अनेके अत्र विद्वांसः आसन्, सहृदयाः आसन्, साहित्य विद्या निष्णातान्तःकरणाः आसन्। परन्तु तेषां कार्यकाले एतादृश प्रतियोगिताः प्रदर्शनस्य अवसराः न्यूनाः आसन्। यदा एतेषाम् आगमनम् अभवत् तदारभ्य चित्रं परिवर्तितम् अस्ति। अतः अत्र एतेषाम् आगमनेन एतेपि उक्तवन्तः स्वभाषणे पूर्व संस्थासु यत्र यत्र एते कार्यम् अकुर्वन्